व्रतधारिणी धीमहि तन्नो पितृ प्रचोदयात्। ॐ पितृगणाय विद्महे जगतधारिणी धीमहि तन्नो पितृ प्रचोदयात्। ॐ पितृगणाय विद्महे जगतधारिणी धीमहि तन्नो पितृ प्रचोदयात्। ॐ मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनो हरिः। तदेव लग्नं सुदिनं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते गृहं स्मरामि। ॐ अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वाय स्मरेत् पुण्डरीकाक्ष हवायाभ्यन्तर शुचि। ॐ पुण्डरीकाक्ष पुनातु एकाक्ष पुनातु पुनातु पुण्डरीकाक्षः। तीन बार जल पीना। ओम केशवाय नमः, ओम नारायणाय नमः, ओम माधवाय नमः। हस्तौ प्रक्षाल्य गोविन्दाय नमो नमः। ओम पृथिवीति मन्त्रस्य सुतलं छन्दः कुर्मो देवता आसन पवित्रकर्णे विनियोगः। पृथ्वी त्वा लोका देवी त्वं विष्णार्धा त्वं च धारे मां देवी। स्वस्ति न इन्द्रो वृद्धकर्मसाक्षरे नमः। इमानि गन्धाक्षत पुष्पाणि समर्पयामि। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। विष्णवे नमः, विष्णवे नमः, विष्णवे नमः। हरिः ओम। द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। यतो यतः समीहसे ततो नो शन्नः गुरुप्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु। श्रीमन्महागणाधिपते नमः। लक्ष्मीनारायणाभ्यां नमः। मामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। शशिपुरन्दराभ्यां नमः। मातापितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमो नमः। विश्वेशं माधवं दुण्डिं, विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकर्णिकां। वक्रतुण्डमहाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरं सरस्वतीं प्रणम्यादौ सर्वकामार्थसिद्धये। सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमो नमः। मङ्गलमूर्तये नमः। सङ्कल्पः। ॐ विष्णुर्विष्णुर्विष्णुः। श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञा प्रवर्तमानस्य अद्य श्रीब्रह्मणो निरुक्ति श्वेतवाराहकल्पे वैवस्वत अष्टाविंशतियुगे कलयुगे कलिप्रचरणे जम्बूद्वीपे भारतवर्षे भरतखण्डे प्रदेशान्तर्गते अविमुक्त बिहारप्रदेशे गयामण्डलान्तर्गते मानपुरग्रामे श्री श्री सूर्य दक्षिणायने हेमंत ऋषौ अमावस्यां तिथौ कृष्णपक्षे। अपना नाम गोत्र ले लीजिए, अपनी माता जी का ध्यान करते हुए। गोत्र। मिथुना कुला गोत्र वेत्सा माणिक्याला राव नाम कौशिकासा गोत्र बाई SR Krishnamurthy नाम वलुलुल्ला गोत्र रंगमान यालमंची नाम वेलिचारला गोत्र थारुण कुमार रेड्डी सेनकुम नाम पीड़ितपाला भगवान रेड्डी नाम गाना गोत्र अनिल कुमार नाम एफ गोत्र शेखु सैदुल नाम भारद्वाज गोत्र प्रवेश कुमार पांडे नाम कौंडिन्यसा गोत्र पंडरिक वेंकट रामाराव नाम अलीमन गोत्र राजेंद्र दास नाम उत्कला गोत्रम पेनुगोंडा यदुकोंडालू नाम भारद्वाज गोत्र रूप नारायण नाम शिव गोत्र सतीश नाम कश्यप गोत्र महुया जायसवाल नाम भारद्वाजस गोत्र पार्वती देवी नाम संडिलो गोत्र संडिले गोत्र सौम्यजीत पांजा नाम नीलेश गोत्र। राखी घोष नाम, अक्षता राय गोत्र राजेश नंद नाम, कौशिक गोत्र संदीप आपटे नाम, भारद्वाज गोत्र कृष्ण मोहन वाई नाम, संडिलो गोत्र संदीप संतरा नाम, कश्यपसा गोत्र काकरपर्थी वीरा वेंकट सत्यरमण श्रीकांत नाम, सांडिल्य गोत्र येलेपड्डी मायाधिली नाम, पोगुनोला गोत्र कोटापति हरिबाबू नाम, पायडीपाला गोत्र राजशेखर अदापा नाम, संडिलो गोत्र सौम्य शंकर डे नाम, सनागा ब्रह्मर्षि गोत्र बालाजी सन्नामुरी नाम, मेदुनाकुला गोत्र संपत कुमार के नाम, श्री सीतेला गोत्र वेंकन्ना राजा मल्ला नाम, सुतिवर्धन भम्मा ऋषि गोत्र श्री राम जोजू शिव नाम, सुतिवर्धन भम्मा ऋषि गोत्र श्री राम जोजू शिव कुमार नाम, सिरियाला गोत्र देव त्रिमूर्थुल नाम, रामानुज गोत्र वैद्य वेंकटरमन नाम, कश्यप गोत्र नारायण रेड्डी नाम, हजरसा गोत्र अब्रू जानकी नाम, गोगीपुडी गोत्र पवन गोनुगुंटला नाम, कश्यप गोत्र कोंडा देव कृपा रेड्डी नाम, कैंदी गोत्र दसारी मल्लिकार्जुन राव नाम, कश्यप गोत्र वेंकट सूर्य सूर्य शिवजी शर्मा नाम, वर्धयस गोत्र प्रकाश जी के नाम, सांडिल्य गोत्र वेंकटरमन मूर्ति नाम, मुदिनोला गोत्र TNSR Ruchi Kumar नाम, कस्तूरी गोत्र व्याटला वीरा वेंकट सत्यप्रसाद नाम, पराशर गोत्र डॉक्टर वेंकट रघुनाथ मचावरम नाम, पीड़ीपाला गोत्र ककानी श्रीनिवास नाम, पायाडीपाला गोत्र मुरलीधर थोटा नाम, भारद्वाज गोत्र शिवशंकर मुकमल्ला नाम, काशी गोत्र ददाला वेणुगोपाल वर प्रसाद नाम, एलिसेटला गोत्र हरिप्रसाद चौटापल्ली नाम, कौडियंस गोत्र मुल्लापुड़ी जानकी नाम, कौंडियंसा गोत्र भीमजावल्य प्रभुजी नाम, मार्कदाय गोत्र CH Surendra नाम, मित्र महामुनि गोत्र धनाला कोटा श्राव नाम, नदीकला गोत्र श्रीनिवास रेड्डी डी नाम, कसपाल गोत्र पंदा कोडूरू नाम, कुतस्य गोत्र VRL Bhavani Shankaram नाम, मंडला गोत्र नंजुन दप्पा नाम, चटनीला गोत्र के हरिबाबू नाम, सनातन गोत्र गोलापल्ली पंचम दास नाम, कश्यप गोत्र सुप्रजा पेशाला नाम, बिनकुला गोत्र कोमूरु पूर्णचंद्र नाम, बद्रेव गोत्र विजया प्रभाकर राव नाम, अभोनसा ब्रह्मर्षि गोत्र M महाधीर चुर्यालु नाम, मारेडु गोत्र हरिता श्रीनिवास नाम, स्फूर्ति गोत्र अत्रम गौत कृष्ण नाम, देसटेला गोत्र लक्ष्मण राव कनूरी नाम, भारद्वाज गोत्र कुंवर बहादुर सिंह नाम, ग्रैंडिसिला गोत्र श्याम कुमार नाम, ग्रेबियल गोत्र गगा बजुंदर भुगला नाम, इनुकुला गोत्र थन्नेरू हनुमंतराव नाम, एरुकारवा गोत्र सत्यनारायण रेड्डी ब्रह्मा रेड्डी नाम, गुर्जला गोत्र गोरंटला विजय कुमार नाम, कौशिकसा गोत्र वेंकट सत्य कृष्ण प्रदीप नाम, कश्यप गोत्र राघवेंद्र रचूरी नाम, ईश्वर गोत्र श्री श्री ईश्वर दत्त भक्त बंद्रुम नाम, कश्यप गोत्र सोनी सिंह नाम, पशुपुरेती गोत्र अकुला किशन नाम, उमालेंद्र महर्षि गोत्र बालाजी नाम, कशिका गोत्र मधुसूदन राय नाम, सांडिल्य गोत्र रमाकांत त्रिपाठी नाम, पोगनोला गोत्र कोटापति हरिबाबू नाम, पशुपुनीला गोत्र कर्पूरापू बिजली कुमार नाम, मरीचरुसी गोत्र कर्नाती रामकृष्ण नाम, पेपाला गोत्र थुमटी वेंकट ससैया नाम, गौतमसा गोत्र चिंताकुटा श्रीनिवास राव नाम, एंडिला गोत्र ए कार्तिक रेड्डी नाम, हरितसा गोत्र मोगराला वेंकट सुब्रमण्यम शर्मा नाम, धन्वंतरी गोत्र संजय कुमार सेन गुप्ता नाम, सतरमासा गोत्र पी भुजंगा राव नाम, हरितसा गोत्र TV Krishna Rao नाम, पडिपला गोत्र मंदा श्री गुरुचरण नाम, साधु महाऋषि गोत्र माचा प्रसाद नाम, कौंडन्य गोत्र राम सोमेश्वर राव जुन्नू नाम, वल्ला गोत्र सत्यनारायण राव नाम, पडगाशिला गोत्र सोमा श्रवण कुमार नाम, बडनुकुला गोत्र वनमाला अंजया नाम, कौंडिन्य गोत्र वेंकट लक्ष्मण राव चेंबुलू नाम, पसुनीला गोत्र कीर्ति मीणा नाम, गौतमसा गोत्र सूर्य अनंत दीक्षितुलु रकुदित्य नाम, मौदल्य गोत्र स्मिता हरीश नाम, कौंडिन्य गोत्र श्री we Narayan नाम, विपल्ल गोत्र उशुरिकारपल्ली सुधीर नाम, कश्यप गोत्र नागेश्वर राव नाम, पशुपुनित गोत्र हरीश नाम, कोनाला गोत्र चिन्नी भारती नाम, काशी गोत्र शिवशंकर राव नाम, कश्यप गोत्र लक्ष्मा नाम, सतमर्षण गोत्र शनमुगम दसगंधी नाम, कश्यप गोत्र नागरदास चावड़ा नाम, कश्यप गोत्र गोपालदास चावड़ा नाम, कश्यप गोत्र तारामती चावड़ा नाम, कश्यप गोत्र महेश भाई चावड़ा नाम, कश्यप गोत्र रीताबेन चावड़ा नाम, कश्यप गोत्र विशाल सिंह चावड़ा नाम, कश्यप गोत्र कृति चावड़ा नाम, कश्यप गोत्र निहार चावड़ा नाम, कश्यप गोत्र स्वाति चावड़ा नाम, कश्यप गोत्र रियांश चावड़ा नाम, कश्यप गोत्र लक्ष्मी चावड़ा नाम, चंदेश्वर गोत्र नारद कांति रामकृष्ण नाम, वक्रतुक महर्षि गोत्र के तांडव कृष्ण नाम, पुलस्तय गोत्र कोटलाडा सिंह माचलम नाम, मामेला गोत्र सत्यप्रकाश तमुल्ला नाम, कौंडिन्य गोत्र हनुमंडलू विकुर्थी नाम, चेतनुरी गोत्र मनस्व जवधि जय पद्मावती नाम, भृंगी गोत्र इलाभ्रदी मलेश्यम नाम, गौतम गोत्र सोनल मेहता नाम, कश्यप गोत्र प्रसाद प्रेमानाथ राउत नाम, कश्यप गोत्र अशोक कुमार दास नाम, भारद्वाज गोत्र दिनेश प्रसाद देवली नाम, कौशिकसा गोत्र कोम्मा राजू वेंकट सत्यनारायण नाम, जानकुला गोत्र सुजाता नाम, कौशेषा गोत्र श्री पेरुम्बधूरी लक्ष्मी नरसिम्हावन स्वामी नाम, भारद्वाजा गोत्र नंद कुमार राममूर्ति शर्मा नाम। श्रुति स्मृति पुराणोक्त फल प्राप्त्यर्थम कायिक वाचिक मानसिक सांसर्ज्ञाता ज्ञात सकल दोष निवारार्थम श्री तुलसी दल अर्चन ब्राह्मण द्वारा अहम च करिष्ये। शुभम बौद्ध संकल्प सत्यम बौद्ध संकल्प। हरि ओम गणानां त्वा गणपति गुं हवाम प्रियाणां त्वा प्रियपति गुं हवामहे निधीनां त्वा निधिपति गुं वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्म अम्बे अम्बिकेम्बा केन मानयति कसन सत्कः सुभद्रिकां काम्पीलवासिनीं। गं गणपते नमः, गौर्यै नमः। इमानि गन्धाक्षतपुष्पाणि समर्पयामि। इदं विष्णुर्विचक्रमेत्रे धानि दधे पदं समूढमस्य पागुंसुरे स्वाहा। सर्वोपचारार्थे इमानि गन्धाक्षतपुष्पाणि समर्पयामि। ॐ चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्रार्द्वायुसप्राणसमुखादग्निरजायत। हस्तौ प्रक्षाल्य नैवेद्य लगा हुआ नैवेद्य स्पर्श करा के यहीं रख दीजिए, वहीं रख दीजिए। ॐ नाभ्या आसीदन्तरिक्षगुं शेषोऽद्यौ समवर्तत पद्भ्यां भूमिर्दिशाः श्रोत्रार्तथा लोकाम् अकल्पयन्। ॐ विष्णवे नमः, ॐ विष्णवे नमः, ॐ विष्णवे नमः, ॐ विवस्वै नमः, ॐ वषट्काराय नमः, ॐ भूतकृते नमः, ॐ भूतभृते नमः, ॐ भावाय नमः, ॐ भूतात्मने नमः, ॐ भूतभावनाय नमः, ॐ पूतात्मने नमः, ॐ परमात्मने नमः, ॐ मुक्तानां नमः, ॐ अव्यजाय नमः, ॐ पुरुषाय नमः, ॐ साक्षुरे नमः, ॐ क्षेत्रज्ञाय नमः, ॐ अक्षराय नमः, ॐ योगाय नमः, ॐ योगविदां नेत्रे नमः, ॐ प्रधानपुरुषेश्वराय नमः, ॐ नारसिंहवपुषे नमः, ॐ श्रीमते नमः, ॐ केशवाय नमः, ॐ आदित्याय नमः, ॐ पुरुषोत्तमाय नमः, ॐ सर्वाय नमः, ॐ सर्वाय नमः, ॐ शिवाय नमः, ॐ भूताय नमः, ॐ स्थामणे नमः, ॐ संभवाय नमः, ॐ भावनाय नमः, ॐ भर्त्रे नमः, ॐ प्रभवाय नमः, ॐ प्रभवे नमः, ॐ ईश्वराय नमः, ॐ स्वयंभुवे नमः, ॐ शंभवे नमः, ॐ आदित्याय नमः, ॐ पुष्कराक्षाय नमः, ॐ महास्वनाय नमः, अनादिनिधनाय नमः, ॐ धात्रे नमः, ॐ विधात्रे नमः, ॐ धातुरुत्तमाय नमः, अप्रमेयाय नमः, ॐ श्रीकेशाय नमः, ॐ पद्मनाभाय नमः, ॐ विश्वकर्मणे नमः, ॐ मनवे नमः, ॐ त्वष्ट्रे नमः, स्थविष्ठाय नमः, अग्रहाय नमः, शाश्वताय नमः, ॐ कृष्णाय नमः, ॐ प्रतर्दनाय नमः, ॐ पवित्राय नमः, ॐ मङ्गलाय नमः, ॐ ईशानाय नमः। ओम प्राणदाय नमः। ओम प्राणाय नमः। ओम ज्येष्ठाय नमः। ओम श्रेष्ठाय नमः। ओम प्रजापतये नमः। हिरण्यगर्भाय नमः। भूगर्भाय नमः। माधवाय नमः। मधुसूदनाय नमः। ईश्वराय नमः। विक्रमणे नमः। धन्विने नमः। मेधाविने नमः। विक्रमाय नमः। क्रमाय नमः। अनुत्तमाय नमः। दुराधर्षाय नमः। कृतज्ञाय नमः। कृतये नमः। सुरेशाय नमः। शरणाय नमः। शर्मणे नमः। विस्वरेतसे नमः। प्रज्ञाभवाय नमः। अह्ने नमः। संवत्सराय नमः। व्यालाय नमः। प्रत्ययाय नमः। सर्वदर्शनाय नमः। अजाय नमः। सर्वेश्वराय नमः। सिद्धाय नमः। सिद्धये नमः। सर्वादये नमः। अच्युताय नमः। वृषाकपये नमः। अमेयात्मने नमः। वसवे नमः। वसुमनसे नमः। सत्याय नमः। सतात्मने नमः। संमिताय नमः। समाय नमः। अमोघाय नमः। पुंडरीकाक्षाय नमः। वृषकर्मणे नमः। वृषाकृतये नमः। रुद्राय नमः। बहुशीर्षे नमः। बभ्रवे नमः। विश्वयोनये नमः। शुचिस्रवसे नमः। अमृताय नमः। वरारोहाय नमः। महातपसे नमः। सर्वगाय नमः। सर्वविद्भानवे नमः। विश्वक्सेनाय नमः। धनार्दनाय नमः। वेदाय नमः। वेदविदे नमः। अभ्यंगाय नमः। वेदांगाय नमः। वेदविदे नमः। कवये नमः। लोकाध्यक्षाय नमः। सुराध्यक्षाय नमः। धर्माध्यक्षाय नमः। कृताकृताय नमः। चतुरात्मने नमः। चतुर्व्यूहाय नमः। चतुर्द्रष्टाय नमः। चतुर्भुजाय नमः। भ्राजिष्णवे नमः। भोजनाय नमः। भोक्त्रे नमः। सहिष्णवे नमः। सर्गाय नमः। धृतात्मने नमः। नियमाय नमः। यमाय नमः। वेद्याय नमः। सदायोगिने नमः। विरग्ने नमः। माधवाय नमः। मधवे नमः। अतीन्द्रियाय नमः। महामायाय नमः। महोत्साहाय नमः। महाबलाय नमः। महाबुद्धये नमः। महावीर्याय नमः। महाशक्तये नमः। महाद्युतये नमः। अनिर्देश्य वपुषे नमः। श्रीमते नमः। अमेयात्मने नमः। महादृशे नमः। महेश्वासाय नमः। महीभर्त्रे नमः। श्रीनिवासाय नमः। सतांगतये नमः। अनिरुद्धाय नमः। सुरानंदाय नमः। गोविंदाय नमः। गोविदांपतये नमः। मरीचये नमः। दमनाय नमः। हंसाय नमः। सुपर्णाय नमः। भुजगोत्तमाय नमः। हिरण्यनाभाय नमः। सुतपससे नमः। पद्मनाभाय नमः। प्रजापतये नमः। अमृत्यवे नमः। सत्यपराक्रमाय नमः। निमिषाय नमः। अनिमिषाय नमः। वाचस्पतिरुदारुधये नमः। अग्रण्ये नमः। ग्रामण्ये नमः। श्रीमते नमः। न्यायाय नमः। सहस्रमूर्धने नमः। विश्वात्मने नमः। सहस्राक्षाय नमः। सहस्रपते नमः। आवर्तनाय नमः। निवृत्तात्मने नमः। संवृताय नमः। संप्रमर्दनाय नमः। वह्नये नमः। अनिलाय नमः। धरणीधराय नमः। सुप्रसादाय नमः। प्रसन्नात्मने नमः। विश्वदृशे नमः। विश्वभुजे नमः। विभवे नमः। सत्कर्त्रे नमः। सत्कृताय नमः। साधवे नमः। जह्नवे नमः। नारायणाय नमः। नाराय नमः। असंख्ययेयाय नमः। विशिष्टाय नमः। शिष्टकृते नमः। शुचये नमः। सिद्धार्थाय नमः। सिद्धसंकल्पाय नमः। सिद्धिदाय नमः। महेंद्राय नमः। महेंद्राय नमः। वसुदाय नमः। वशवे नमः, नैकरूपाय नमः, बृहद्रूपाय नमः, शिपिविष्टाय नमः, प्रकाशनाय नमः, प्रकाशात्मने नमः, प्रतापनाय नमः, रिद्धाय नमः, मंत्राय नमः, चंद्राशवे नमः, अमृतांशुद्भवाय नमः, भानवे नमः, शशिबिन्दवे नमः, औषधाय नमः, सुरेश्वराय नमः, सत्यधर्मपराक्रमाय नमः, पावनाय नमः, अनलाय नमः, कामग्ने नमः, कामकृते नमः, कान्ताय नमः, कामाय नमः, कामप्रदानाय नमः, प्रभवे नमः, युगादिकृते नमः, युगावर्ताय नमः, नैकमायाय नमः, महाशनाय नमः, अदृशाय नमः, अव्यक्तरूपाय नमः, सहस्रजिते नमः, प्राणाय नमः, प्राणदाय नमः, वासवानुजाय नमः, अपांनिधये नमः, अधिष्ठाय नमः, अप्रमत्ताय नमः, प्रतिष्ठिताय नमः, स्कंदाय नमः, स्कंदधराय नमः, धुर्याय नमः, वरदाय नमः, वायुवाहनाय नमः, वासुदेवाय नमः, बृहद्भानवे नमः, आदिदेवाय नमः, पुरंदराय नमः, अशोकाय नमः, तारणाय नमः, ताराय नमः, शूराय नमः, शौरये नमः, जनेश्वराय नमः, अनुकूलाय नमः, शतावरताय नमः, पद्मिने नमः, पद्मनाभाय नमः, अरविंदाक्षाय नमः, पद्मगर्भाय नमः, शरीरभृते नमः, महर्धये नमः, ऋद्धाय नमः, वृद्धात्मने नमः, महाक्षाय नमः, गरुडध्वजाय नमः, अतुलाय नमः, शरभाय नमः, भीमाय नमः, समयज्ञाय नमः, अमिताशनाय नमः, उद्भवाय नमः, शोभणाय नमः, देवाय नमः, श्रीगर्भाय नमः, परमेश्वराय नमः, करणाय नमः, कारणाय नमः, कर्त्रे नमः, विकर्त्रे नमः, गहनाय नमः, गुहाय नमः, व्यवसायाय नमः, संस्थानाय नमः, स्थानदाय नमः, ध्रुवाय नमः, परर्धये नमः, परमस्पृष्टाय नमः, तुष्टाय नमः, पुष्टाय नमः, शुभेक्षणाय नमः, रामाय नमः, विरामाय नमः, विरजाय नमः, मार्गाय नमः, नेयाय नमः, नयाय नमः, अनयाय नमः, वीराय नमः, शक्तिमतां श्रेष्ठाय नमः, धर्माय नमः, वैकुंठाय नमः, पुरुषाय नमः, प्राणाय नमः, प्राणदाय नमः, प्रणवाय नमः, पृथवे नमः, हिरण्यगर्भाय नमः, शत्रुघ्नाय नमः, विस्ताराय नमः, स्थावरस्थानवे नमः, प्रमाणाय नमः, बीजमव्ययाय नमः, अर्थाय नमः, अनर्थाय नमः, महाकोशाय नमः, महाभोगाय नमः, महाधनाय नमः, अनिर्विण्णाय नमः, सविष्ठाय नमः, अभुवे नमः, धर्मयूपाय नमः, महामखाय नमः, नक्षत्रनेमिने नमः, नक्षत्रिणे नमः, क्षमाय नमः, क्षामाय नमः, समीहनाय नमः, यज्ञाय नमः, इज्याय नमः, महेज्याय नमः, कर्तवे नमः, सत्राय नमः, सतांगतये नमः, सर्वदर्शिने नमः, मुक्तात्मने नमः, सर्वयज्ञाय नमः, ज्ञानमुत्तमाय नमः, सुव्रताय नमः, सुमुखाय नमः, सूक्ष्माय नमः, सुघोषाय नमः, सुखदाय नमः, महेश्वराय नमः, मनोहराय नमः, वीरबाहवे नमः, विदारणाय नमः, स्वापनाय नमः, क्षराय नमः, अक्षराय नमः, अविज्ञात्रे नमः, सहस्रांशवे नमः, विधात्रे नमः, कृतलक्षणाय नमः, गभस्तिनेमये नमः, सत्वस्थाय नमः, भूतमहेश्वराय नमः, आदिदेवाय नमः, महादेवाय नमः, देवेशाय नमः, देवभृद्गुरुवे नमः, उत्तराय नमः, गोपतये नमः, ज्ञानगम्याय नमः, पुरातनाय नमः, शरीरभूतभृते नमः, भोक्तरे नमः, कपीन्द्राय नमः, सोमपाय नमः, अमृतपाय नमः, सोमाय नमः, पुरुजिते नमः, पुरुषोत्तमाय नमः, विनयाय नमः, जयाय नमः, सत्यसंधाय नमः, दाशार्हाय नमः, जीवाय नमः, मुकुंदाय नमः, अमित विक्रमाय नमः, अंभोनिधये नमः, अनंतात्मने नमः, कृतज्ञाय नमः, मेदिनीपतये नमः, त्रिपदाय नमः, महाशृंगाय नमः, कृतांतकृते नमः, महावराहाय नमः, गोविंदाय नमः, सुषेणाय नमः, कनकांगदने नमः, गुह्याय नमः, गभीराय नमः, गहनाय नमः, गुप्ताय नमः, वेदसे नमः, स्वांगाय नमः, अजिताय नमः, कृष्णाय नमः, दृढ़ाय नमः, अच्युताय नमः, अनंताय नमः, वरुणाय नमः, वृक्षाय नमः, पुष्कराक्षाय नमः, महामनसे नमः, भगवते नमः, भग्ने नमः, आनंदे नमः, वनमालिने नमः, हलायुधाय नमः, ज्योतिरादित्याय नमः, गजसत्तमाय नमः, दारुणाय नमः, शुभांगाय नमः, शांतिदाय नमः, कुमुदाय नमः, कुवलेशाय नमः, गोपतये नमः, गोप्त्रे नमः, अनिवर्तिने नमः, क्षेमकृते नमः, शिवाय नमः, श्रीवासाय नमः, श्रीपतये नमः, श्रीमतांबराय नमः, श्रीदाय नमः, श्रीसाय नमः, श्रीनिवासाय नमः, श्रीनिधये नमः, श्रीविभावनाय नमः, श्रीधराय नमः, श्रीकराय नमः, सर्वतश्चक्षुके नमः, अनिशाय नमः, अमितविक्रमाय नमः, कालनेमिघ्ने नमः, वीराय नमः, शौरये नमः, शूरगणेश्वराय नमः, त्रिलोकात्मने नमः, त्रिलोकेशाय नमः, केशवाय नमः, केशवाय नमः, हरये नमः, कामदेवाय नमः, कामपालाय नमः। कामदेवाय नमः, कामपालाय नमः, कामिने नमः, कांताय नमः, अनिर्देशवपुषे नमः, विष्णवे नमः, वीराय नमः, अनंताय नमः, धनंजयाय नमः, ब्रह्मण्याय नमः, ब्रह्मकृते नमः, ब्रह्मणे नमः, ब्रह्मणे नमः, ब्रह्मविवर्धनाय नमः, ब्रह्मविदे नमः, महातेजसे नमः, महाकर्मणे नमः, महोरगाय नमः, महाकृतवे नमः, महायज्ञवे नमः, महायज्ञाय नमः, महाहविषे नमः, वसुरेदसे नमः, वसुप्रदशे नमः, वासुदेवाय नमः, वसुमनसे नमः, हविखे नमः, सद्गतये नमः, सत्कृतये नमः, सत्तायै नमः, सद्भूतये नमः, सत्परायणाय नमः, सूरसेनाय नमः, अमूर्तिमते नमः, अनेकमूर्तये नमः, मानदाय नमः, मान्याय नमः, मेधजाय नमः, सुमेधसे नमः, सत्यमेधसे नमः, धराधराय नमः, तेजोवृषाय नमः, द्युतिधराय नमः, निग्रहाय नमः, व्यग्राय नमः, नैकशृंगाय नमः, गदाग्रजाय नमः, चतुर्मूर्तये नमः, चतुर्बाहवे नमः, चतुर्व्यूहाय नमः, चतुर्गतये नमः, चतुरात्मने नमः, चतुर्भावाय नमः, चतुर्वेदविदे नमः, एकपदे नमः, समावर्ताय नमः, दुर्जयाय नमः, दुर्लभाय नमः, दुर्गमाय नमः, दुर्गाय नमः, शुभांगाय नमः, महाहृदाय नमः, महागर्ताय नमः, महाभूयाय नमः, महानिधये नमः, कुमुदाय नमः, कुंदराय नमः, कुंदाय नमः, परजन्याय नमः, पावनाय नमः, अनिलाय नमः। सर्वज्ञाय नमः। सुलभाय नमः। सुव्रताय नमः। सिद्धाय नमः। अचिन्त्याय नमः। आश्रमाय नमः। श्रमणाय नमः। क्षामाय नमः। दण्डाय नमः। दमयित्रे नमः। दमाय नमः। अपराजिताय नमः। ज्योतिषे नमः। सुरुचये नमः। हुतभुजे नमः। स्वस्तिभुजे नमः। स्वस्ति दक्षिणाय नमः। रौद्राय नमः। कुण्डलिने नमः। चक्रिणे नमः। विक्रमिणे नमः। शब्दादिगाय नमः। शब्दसहाय नमः। सर्वरीकराय नमः। यज्ञाय नमः। यज्ञपतये नमः। संताय नमः। वैखानाय नमः। देवकीनंदनाय नमः। क्षितिसाय नमः। पापनाशाय नमः। नंदकिने नमः। सार्ंगधन्वने नमः। गदाधराय नमः। अक्षोभ्याय नमः। सर्वप्रहरणायुधाय नमः। विष्णवे नमः। विष्णवे नमः। विष्णवे नमः। शांतागारं भुजगशयनं कुशिले जाम्य लक्ष्मीकान्तं कमलनयनं योगिभिर्जानगम्यं वन्दे विष्णुं भवभय सर्वलोकैकनाथं। विष्णवे नमः। विष्णवे नमः। विष्णवे नमः। हस्ते जलमादाय बोलिए अनेन, अनेन हाथ में जल लीजिए, बोलिए अनेन तुलसी दल अर्चन महा विष्णवे नमः। तुम उपकार सुग्रीव किन राम मिलाय राजपद धीना। तुमरो मंत्र विभीषण माना केश्वर भय सब जग जाना। जुग सहस्र जोजन पर भानु प्रभो मुद्रिका मिल मुख माही। जलधि लागी गए अचरज नाहि। दुर्गम काज जगत के जेत सुगमानुग्रह तुमरे ते। राम दुआरे तुम रखवारे तन आज्ञा बिनु पैसारे। सब सुख है तुम्हारी शरण तुम रक्षक काहो को डरना। आपन तेज समारो आपे तीनों लोक हाकते। भूत पिशाच निकट नहीं आवे महावीर जब नाम सुनावे। नासे रोग हरे सब पीरा पीरा संकट हनुमान छुड़ावे। मन क्रम वचन ध्यान जो लावे सब पर राम तपस। तिनके सुशील आरती तैयार करो। तो कोई लाभ चारों जुग पर ताप तुम्हारा है प्रसिद्ध जगत उजियार। साधु संत के तुम रखवारे अष्ट सिद्धि नौ निधि के दाता। असबर दीन जानकी माता। राम रसायन तुम्हारे पास सदा रहो रघुपति के दासा। तुम्हारे भजन राम को पास जन्म जन्म के दुख बिसरा। अंत काल रघुबर जान जहाँ जन्म हरि भक्त कहाई। और देवता से सर्व सुख करहि संकट कटे मिटे सब पीर। जो सुमिरे हनुमत बलबीरा। जय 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 हनुमान गोसा। कृपा करहु गुरुदेव की नाथ। जो सत बार पाठ कर कोई छूटहि बंदि महासुख हो। जो यह पढ़े हनुमान चालीसा होय सिद्धि सा ऐसा। तुलसीदास सदा हरि चेरा की जय नाथ हृदय महाडेर। पवन तनय संकट हरना मंगल मूर्ति रूप। राम लखन सीता सहित हृदय बसौ सुर भूप। सियावर रामचंद्र की जय। लाडले लखन लाल की जय। पवन सुत हनुमान की जय। की सेवा। ओम जय जगदीश हरे। ओम जय जगदीश हरे। स्वामी जय जगदीश हरे। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्द भवं भवामि सहितं नमामि। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविडं त्वमेव सर्वं मम देव देव। कदली गर्भसम्भूतं कर्पूरेण प्रदीपितम् आरार्तिकमहं कुर्वे पश्यमे वरदो भव पश्यमे वरदा भव। जलेन शीतलीकरणं। बाएं हाथ में आरती लेके दाएं हाथ से भगवान को आरती दिखाइए। आरार्तिक ग्रहणम मंत्र पुष्पांजलि। चारों दिशा में से घूम जाइए आरती लेके, इधर से ऐसे, इधर से। वहां आरती रख दीजिए। मंत्र पुष्पांजलि। हरि ओम। जदने यजन्त देवास्तानि धर्म विप्रथमान्यासन्न इहनाकं महिमानः सचन्त जतर पूर्वे साध्याः सन्ति देवाः। नाना सुगंध पुष्पाणि यथा कालोद्भवानि च पुष्पांजलिर्मया दत्ता गृहाण परमेश्वर गृहाण परमेश्वर। मंत्र पुष्पांजलि समर्पयामि। छोड़ दीजिए। नमः सर्व, प्रणाम करिए। नमः सर्वहितार्थाय, झुककर नमः सर्वहितार्थाय जगदाधार हेतवे साष्टांगोऽयं प्रमाणस्तु प्रयत्नेन मया कृतः। एक बार प्रेम से बोलिए बाबा विश्वनाथ की जय। धर्म की, अधर्म का, प्राणियों में विश्व का, गौ हत्या, गौ माता की, अपने अपने गुरुदेव भगवान की, स्वामी जी महाराज की, धर्म सम्राट स्वामी करपात्री जी महाराज की। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःख भाग् भवेत्। ओम शांति शांति शांति। नमः पार्वती पतये। हर हर महादेव शंभो। सर्वानंद करे सदा शुभ करे। काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बन करि माता अन्नपूर्णेश्वरी। छंद समस्त वर्णन करे शंभो त्रिभुवन करे। हरि।